पठत संस्कृतं वदतु संस्कृतं लसतु संस्कृतं चिरं गृहे गृहे च पुनरपि ज्ञानवैभवं वेदवाङ्मयं लसति यत्र भवभयापहारि मुनिभिरार्जितं कीर्तिरार्जिता यस्य प्रणयनात् व्यासभास कालिदास बाण मुख्य कविभिः स्थानमूर्जितं यस्य मन्वते वाग्विचिन्तका हि वाक्षु यस्य वीक्ष्य मधुरतां यद्विना जना नैव जानते भारतीय संस्कृतिं सनातनाभिधाम्बरां जयतु संस्कृतं संस्कृतिस्तथा संस्कृतस्य संस्कृतेश्च प्रणयनाच्च मनुकुलम् जयतु संस्कृतं जयतु मनुकुलम् जयतु जयतु संस्कृतं जयतु जयतु मनुकुलम् जयतु जयतु संस्कृतं जयतु जयतु मनुकुलम्। नमस्ते। हरे कृष्ण। हरे कृष्ण। हरे कृष्ण। हरे कृष्ण माता जी। हरे कृष्ण। देवः अस्ति बालकः नमति। देवः अस्ति बालकः नमति। बालकः देवं नमति। बालकः देवं नमति। कृष्णः अस्ति बालकः नमति। बालकः कृष्णं नमति। बालकः कृष्णं नमति। जनकः अस्ति बालकः नमति। बालकः जनकं नमति। पितामहः अस्ति बालकः नमति। बालकः पितामहं नमति। सम्यक्। जनकः अस्ति बालकः नमति। जनकं बालकः जनकं नमति। सम्यक्। पितामहः अस्ति बालकः नमति। बालकः पितामहं अस्ति नमति। सम्यक्। पितामहं नमति। जनकः कृष्णः अस्ति बालकः नमति। बालकः कृष्णं नमति। देवः अस्ति बालकः नमति। बालकः देवं नमति। उत्तमं। बालकः देवं नमति। बालकः कृष्णं नमति। बालकः जनकं नमति। गजः अस्ति बालकः पश्यति। बालकः गजं पश्यति। बालकः गजं पश्यति। शुनकः भौ भौ। शुनकः अस्ति बालकः पश्यति। बालकः शुनकं पश्यति। सम्यक्। मार्जारः म्याऊ म्याऊ। मार्जारः अस्ति बालकः पश्यति। बालकः मार्जारं पश्यति। सम्यक्। उत्तमं। बालकः मार्जारं पश्यति। बालकः जनकं पश्यति। बालकः गजं पश्यति। बालकः शुनकं पश्यति। बालकः जनकः जनकं। वदतु। जनकः जनकं। जनकः जनकं। स्यूतः स्यूतं। स्यूतः स्यूतं। हस्तः हस्तं। हस्तः हस्तं। देवः देवं। कृष्णः कृष्णं। सम्यक्। कृष्णः कृष्णं। जनकः जनकं। पितामहः पितामहं। गणेशः गणेशः गणेशं। गणेशः पुनः पुनः गणेशः शिवः शिवं। अध्यापकः अध्यापकम् सहोदरः
सहोदरः सहोदरः सहोदरम् सहोदरम् गायकः गायकः गायकं गायकम् सम्यक् उत्तमं पूर्णतारा भगिनी नटः नटः नटहम् बालकः बालकं नटः नटहम् पूर्णतारा भगिनी नटः नटम् पुनः नटः नटम् सम्यक् नर्तकः नर्तकः नर्तकम् गजः गजः गजहम् बालकः बालकं बालकः बालकम् गजः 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 कम् गजं गजम् पुनः गजः गजम् सम्यक् काकः काकः काकहम् काकम् उत्तमं घटः घटः घटकम् घटकम् घटः नटः नटं वदतु नटः नटः नटम् घटः घटः घटम् उत्तमं सम्यक् काकः काकः काकम् उत्तमं सम्यक् भगिनी गायत्री भगिनी विद्यालयः विद्यालयः विद्यालयं कार्यालयः कार्यालयः कार्यालयं चषकः चषकः चषकं सम्यक् उत्तमं भगिनी धन्यवादः शर्मिला भगिनी चषकः चषकः चषकं चमसः चमसः चमसं घटः घटः घटं वेदः वेदः वेदं पाठः पाठः पाठं वृक्षः वृक्षः वृक्षं सम्यक् उत्तमं वनमाली भगिनी अस्ति किल वनमाली भगिनी वनमाली दास प्रभुजी अस्ति वा वदति वा अस्तु अन्य कोऽपि वक्तुम् इच्छति चेत् कृपया अन्म्यूट् करोतु वदतु हस्तम् उन्नयतु हैंड रेज शीघ्रम् वदति वा कोऽपि जनकराजदास प्रभुजी वदति वा आं माताजि शुनकः शुनकः शुनकं मार्जारः मार्जारः मार्जारं गजः गजः गजं सम्यक् उत्तमं श्लोकः श्लोकः श्लोकम् अध्यायः अध्यायः अध्यायम् उत्तमं सम्यक् बालिक पुत्री अस्ति वा आं माताजि वदतु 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 बालकः बालकः वदतु उच्चैः वदतु बालकः बालकं बालकः बालकं He's feeling shy माताजि चिन्ता नास्ति अस्तु अस्तु सम्यक् बालकः बालकं जनकः जनकं स्यूतः स्यूतम् बालिका अस्ति जननी पाठयति जननी बालिकां पाठयति जननी बालिकां पाठयति बालिका अस्ति जननी पाठयति जननी बालिकां पाठयति स्थालिका अस्ति महिला स्वीकरोति महिला स्थालिकां स्वीकरोति महिला स्थालिकां स्वीकरोति स्वीकरोति पाञ्चालिका अस्ति महिला पश्यति महिला पाञ्चालिकां पश्यति सम्यक् महिला पाञ्चालिकां पश्यति पाञ्चालिका पाञ्चालिकां वदतु पाञ्चालिका पाञ्चालिकां पाञ्चालिका पाञ्चालिकां स्थालिका स्थालिका स्थालिकां बालिका बालिका बालिकां महिला महिला महिलां मापिका मापिका मापिकां कुञ्चिका कुञ्चिका कुञ्चिकां
सम्यक् अध्यापिका अध्यापिका अध्यापिकाम् सम्यक् शर्मिला भगिनी गायिका गायिका गायिकां छात्रा छात्रा छात्रां सम्यक् वृद्धा वृद्धा वृद्धां कथा कथा कथां कविता कविता कवितां माला माला मालाम् उत्तमं पूर्णतारा भगिनी बालिका बालिका बालिकाम् स्थालिका स्थालिका स्थालिकाम् पाञ्चालिका पाञ्चालिका पाञ्चालिकाम् सम्यक् उत्तमं गायत्री भगिनी गायिका गायिका गायिकां महिला महिला महिलाम् अध्यापिका अध्यापिका अध्यापिकाम् अयोध्या अयोध्या अयोध्ये और अयोध्याम् सम्यक्। अयोध्याम् अयोध्या अयोध्याम जनकराज प्रभुजी स्थालिका स्थालिका स्थालिकां मापिका मापिका मापिकां छुरिका छुरिका छुरिकां कुञ्चिका कुञ्चिका कुञ्चिकां सम्यक् बालकः बालकं चषकः चषकं चमसः चमसं बालिका बालिकां स्थालिका स्थालिकां तां मापिका मापिकां सम्यक् उत्तमम् पुत्री अस्ति जननी पाठयति जननी पुत्रीं पाठयति पुत्री अस्ति जननी पाठयति जननी पुत्रीं ीं पाठयति पाठयति नर्तकी अस्ति बालिका पश्यति बालिका नर्तकीं पश्यति सम्यक् उत्तमं बालिका नर्तकीं पश्यति जननी पुत्रीं पाठयति पाठयति अङ्कनी अस्ति महिला स्वीकरोति महिला अङ्कनीं स्वीकरोति सम्यक् उत्तमम् लेखनी अस्ति महिला स्थापयति स्थापयति महिला लेखनीं स्थापयति स्थापयति महिला लेखनीं स्वीकरोति महिला लेखनीं स्थापयति स्थापयति सम्यक् उत्तमं लेखनी लेखनीं लेखनी लेखनीम् अङ्कनी अङ्कनी अङ्कनीं कूपी कूपी कूपीं नर्तकी नर्तकी नर्तकीं जननी जननी जननीं सम्यक् उत्तमं गायत्री भगिनी पुत्री पुत्री पुत्रीं सहोदरी सहोदरी सहोदरीं नर्तकी नर्तकी नर्तकीं जननी जननी जननीम् उत्तमं पूर्णतारा भगिनी लेखनी लेखनी लेखनीम् अङ्कनी अङ्कनी अङ्कनीं घटी घटी घटीं कूपी कूपी कूपीं दर्वी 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 दर्वीं सम्यक् उत्तमं जनकराज प्रभुजी लेखनी लेखनी लेखनीं दूरवाणी दूरवाणी दूरवाणीं कर्तरी कत्तरी कतरीं देहली देहली देहलीं नदी नदी नदीं सरस्वती सरस्वती सरस्वतीं देवी देवी देवीं सम्यक् उत्तमं माताजी आं वदतु काकः घटं पश्यति पश्यति काकः घटं पश्यति काकः शिलाखण्डं घटे स्थापयति आम् उत्तमं सम्यक् जनकराज प्रभुजी कथां वदति वा
कथां वदति अस्तु अनन्तरं वदतु चतुरः काकः अहं वदामि अस्तु चिन्ता नास्ति अन्य कः वदति लेखनी लेखनी अस्तु बालकः बालकं बालिका बालिकां जननी जननीं पुस्तकमस्ति महिला स्वीकरोति महिला पुस्तकं स्वीकरोति करोति महिला पुस्तकं स्वीकरोति चित्रमस्ति महिला पश्यति महिला चित्रं पश्यति मुम्बै नगरमस्ति जनकः गच्छति जनकः मुम्बै नगरं गच्छति गच्छति वनम् अस्ति सिंहः गच्छति सिंहः वनं गच्छति मन्दिरम् अस्ति जननी गच्छति जननी मन्दिरं गच्छति गृहम् अस्ति जनकः गच्छति जनकः गृहं गच्छति गृहम् अस्ति जनकः आगच्छति जनकः गृहम् आगच्छति सम्यक् वनं वनं पुस्तकं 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 सम्यक् नगरं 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 फलं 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 पुस्तकं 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 वनं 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 सम्यक् उत्तमं सरलमस्ति डिम्पल् भगिनी वदति वा प्रयत्नं करोतु एकवारं हरे कृष्ण माताजी हरे कृष्ण वदतु वनं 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 पुस्तकं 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 फलं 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 सम्यक् नगरं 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 गृहं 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 मन्दिरं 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 सम्यक् उत्तमं डिम्पल् भगिनी बालकः बालकं चषकः चषकः चषकं चमसः चमसः चमसं सम्यक् बालिका बालिकां बालिका बालिकां मापिका मापिकां मापिका मापिकां स्थालिका थालिका थालिकां जननी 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 जननीं लेखनी लेखनी लेखनीं अंकनी अंकनी अंकनीं देवी देवी देवीं सम्यक् स्पष्टं बालकः Yes. बालकं बालिका बालिकां जननी जननीं पुस्तकं पुस्तकम् उत्तमम् माताजी प्रश्न प्रश्नः अस्ति पृच्छतु घटं स्थापयति घटे स्थापयति भवान् वदतु कुत्र स्थापयति घटे स्थापयति घटं घटं घटः घटं घटः घटं घटः घटे when do we use ghatam घटे अवगच्छ मन्दम् okay बालकः विद्यालये अस्ति लेखनी हस्ते अस्ति अंकनी हस्ते अस्ति चमसः चषके अस्ति शिलाखण्डः घटे अस्ति चमसः अस्ति जननी स्वीकरोति जननी चमसं स्वीकरोति जननी स्थापयति चमसः अस्ति जननी स्थापयति जननी चमसं स्थापयति जननी चमसं घटे चषके स्थापयति कुत्र स्थापयति चषके चषके स्थापयति चमसं चषके चमसं चषके स्थापयति सम्यक् उत्तमम् रामः विद्यालयः गच्छति रामः विद्यालयं गच्छति वदतु रामः विद्यालयं गच्छति रामः कार्यालयः गच्छति रामः कार्यालयं गच्छति रामः अयोध्या गच्छति रामः अयोध्यां गच्छति
रामः वाटिका गच्छति। रामः रामः वाटिकां गच्छति। रामः देहली गच्छति। रामः रामः देहलीं देहलीं गच्छति। पुनः रामः देहलीं गच्छति। गच्छति। रामः गृहं गच्छति। रामः रामः गृहं गच्छति। रामः मन्दिरं गच्छति। रामः मन्दिरं गच्छति। गच्छति। सम्यक्, उत्तमम्। अस्तु, इदानीम् अहम् उपयुज्य अहं विद्यालयः गच्छामि। अहं विद्यालयं गच्छामि। अहं कार्यालयः गच्छामि। अहं कार्यालयं गच्छामि। अहं कार्यालयं गच्छामि। सम्यक्। गच्छामि। अहम् अयोध्या गच्छामि। अहम् अयोध्यां गच्छामि। अहं वाटिका गच्छामि। अहं वाटिकां गच्छामि। अहं देहली गच्छामि। अहं देहलीं गच्छामि। अहं गृहं गच्छामि। अहं गृहं गच्छामि। अहं मन्दिरं गच्छामि। अहं मन्दिरं गच्छामि। सम्यक्, उत्तमं। स्पष्टं किल? हाँ जी। अनिता वेदः पठति। अनिता वेदं पठति। अनिता वेदं पठति। अनिता कोशः पठति। अनिता कोशं पठति। अनिता भगवद्गीता पठति। अनिता अनिता भगवद्गीतां पठति। अनिता कविता पठति। अनिता कवितां पठति। अनिता कादम्बरी पठति। अनिता अनिता कादम्बरीं पठति। अनिता रामायणं पठति। अनिता रामायणं पठति। अहं वेदः पठामि। अहं वेदं पठामि। अहं कोशः पठामि। अहं कोशं पठामि। अहं भगवद्गीता पठामि। अहं भगवद्गीतां पठामि। अहं कविता पठामि। अहं कवितां पठामि। अहं कादम्बरी पठामि। अहं कादम्बरीं पठामि। अहं रामायणं पठामि। अहं रामायणं पठामि। अहं महाभारतं पठामि। अहं महाभारतं पठामि। भागवतम् अहं भागवतं पठामि। सम्यक्, उत्तमम्। बालकः गच्छति विद्यालयः। बालकः विद्यालयं गच्छति। बालकः गच्छति कार्यालयः। बालकः कार्यालयं गच्छति। पुस्तकालयः। बालकः पुस्तकालयं गच्छति। चिकित्सालयः। बालकः चिकित्सालयं गच्छति। भोजनालयः। बालकः भोजनालयं गच्छति। ग्रन्थालयः। बालकः ग्रन्थालयं गच्छति। सम्यक् गायत्री भगिनी, पुनः बालकः ग्रन्थालयं गच्छति। उत्तमम्। बालकः गच्छति वाटिका। बालकः वाटिकां गच्छति। सर्वे वदन्तु। बालकः गच्छति अयोध्या। बालकः अयोध्यां गच्छति। बालकः कार्यालयं गच्छति। बालकः विद्यालयः विद्यालयं। कार्यालयः कार्यालयं गच्छति। बालकः कार्यालयं गच्छति। जनकः गच्छति अयोध्या। जनकः अयोध्यां गच्छति। देहली। जनकः जनकः दिल्लीं गच्छति। काशी। जनकः काशीं गच्छति। नदी। जनकः नदीं गच्छति और नद्यां गच्छति। नदीं गच्छति। गच्छति आगच्छति विद्यालयं कार्यालयं नदीं अयोध्यां। बालकः गच्छति क्रीडाङ्गणम्।
बालकः क्रीडाङ्गणं क्रीडाङ्गणं गच्छति। गच्छति उद्यानं बालकः बालकः उद्यानं उद्यानं गच्छति गच्छति। वनं बालकः बालकः वनं वनं गच्छति मन्दिरं बालकः मन्दिरं मन्दिरं गच्छति। गच्छति सम्यक् उत्तमम् जननी पश्यति जननी पश्यति चषकः जननी जननी चषकं चषकं पश्यति। पश्यति चमसः जननी जननी चमसं चमसं पश्यति पश्यति। पश्यति चित्रं जननी जननी चित्रं चित्रं पश्यति पश्यति। पुस्तकं जननी जननी पुस्तकं पुस्तकं पश्यति पश्यति। वृक्षः जननी जननी वृक्षं पश्यति सम्यक् वृक्षं पश्यति पश्यति। सम्यक् पश्यति नदी जननी जननी नदीं पश्यति नर्तकी जननी जननी नर्तकीं नर्तकीं पश्यति पश्यति। पश्यति घटी जननी जननी घटीं घटीं पश्यति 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 जननी घटीं पश्यति जननी नदीं पश्यति जननी चित्रं पश्यति बालकः नमति जनकः जनकः बालकः नमति बालकः जनकं नमति। जनकं नमति कृष्णः बालकः कृष्णं नमति देवः बालकः बालकः देवं देवं नमति नमति। शिवः बालकः बालकः शिवं शिवं नमति अध्यापकः बालकः अध्यापकं अध्यापकं नमति नमति। सम्यक् बालकः अध्यापकं नमति बालकः जनकं नमति बालकः नमति जननी बालकः जननीं जननीं नमति। नमति सहोदरी बालकः बालकः सहोदरीं सहोदरीं नमति नमति। सम्यक् उत्तमम् पश्यति पश्यति नमति वदति बालकः कथां वदति बालकः वदति कविता बालकः कवितां वदति श्लोकः बालकः बालकः श्लोकं वदति। वदति मन्त्रः बालकः मन्त्रं वदति सम्यक् कविता बालकः कवितां वदति कथा बालकः कथां वदति बालकः कथां वदति कथां वदति पठति बालकः पठति कविता बालकः कवितां पठति कथा बालकः कथां कथां वदति। वदति पठति रामायणं बालकः रामायणं वदति। पठति पठति। भगवद्गीता बालकः भगवद्गीतां वदति कादम्बरी पठति बालकः कादम्बरीं कादम्बरीं पठति। पठति सम्यक् उत्तमं वाक्यं वदति वा जी वदतु गायत्री भगिनी बालक गायत्री भगिनी वाक्यं वदति वा आम् आम् वदतु। आम् बालकः अस्तु गच्छति जनकः गच्छति कुत्र कुत्र गच्छति वदतु बालकः गच्छति बालकः कार्यालयं गच्छति बालकः वाटिकां गच्छति बालकः देहलीं गच्छति बालकः गृहं गच्छति बालकः कार्यालयं गच्छति बालकः नगरं गच्छति उत्तमं सम्यक् शर्मिला भगिनी जनकः आगच्छति कुत्र कुत्र आगच्छति वदतु जनकः गृहम् आगच्छति जनकः मन्दिरम् आगच्छति जनकः कार्यालयम् आगच्छति जनकः विद्यालयम् आगच्छति जनकः वनम् आगच्छति
जनकः कुत्र कुत्र सम्यक्, उत्तमम्, उत्तमम्। डिम्पल् भगिनी वदतु। बालिका विद्यालयं गच्छति, आम्। बालिका गृहं गच्छति, बालिका कार्यालयं गच्छति, बालिका मुम्बै नगरं गच्छति, उत्तमम्, बालिका वित्तकोशं गच्छति। उत्तमम्, वित्तकोशं गच्छति, उत्तमम्, सम्यक्। बालिका दिल्ल्यां गच्छति, नदी नदीं, देहली देहलीं, पुनः बालिका बालिका देहलीं गच्छति, देहलीं गच्छति, सम्यक्। बालिका नदीं गच्छति। सम्यक्, बालिका नदीं गच्छति। पुण्यतारा भगिनी, वदतु भगिनी। वो मंदिरम मीन्स आलयं देवालयः, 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 देवालयं, मन्दिरं, देवालयं। मन्दिरं। बालिका मन्दिरं गच्छति, बालिका देवालयं गच्छति, सम्यक्। अन्य कः वदति? जनकराजस्वामी वदतु। पुत्रः पश्यति, पुत्रः पश्यति, पुत्रः पुस्तकं पश्यति, पुत्रः स्थालिकां पश्यति, पुत्रः चमसं पश्यति, पुत्रः नदीं पश्यति, पुत्रः देवालयं पश्यति, पुत्रः सङ्गणकं पश्यति, पुत्रः दूरवाणीं पश्यति, पुत्रः लेखनीं पश्यति, पुत्रः पुस्तकं पश्यति, पुत्रः चित्रं पश्यति। उत्तमं, सम्यक्। पूर्णतारा भगिनी। पुत्रः नमति, पुत्रः देवं नमति, सम्यक्। पुत्रः जननी नमति। वदतु। जननी अस्ति, पुत्रः नमति, पुत्रः जननी। अस्तु, अहं वदामि। बालकः बालकं, बालिका बालिकां, जननी जननी, पुस्तकं पुस्तकं। बालक पुत्रः नमति, वदतु वाक्यम्। पुत्रः जननी अस्ति, पुत्रः नमति, पुत्रः जननी जननीं नमति, सम्यक्। सहोदरी अस्ति, पुत्रः नमति, पुत्रः सहोदरी नमति। नर्तकी अस्ति, पुत्रः नमति, पुत्रः नर्तकी नमति। नटी अस्ति, पुत्रः नमति, पुत्रः नटीं नमति। सम्यक्। लेखनी अस्ति, पुत्रः स्वीकरोति, पुत्र लेखनीं स्वीकरोति। अंकनी अस्ति, पुत्रः स्वीकरोति, पुत्रः अंकनीं स्वीकरोति। सम्यक्। मापिका अस्ति, पुत्रः स्वीकरोति, पुत्र मापिकां स्वीकरोति। उत्तमं, सम्यक्। पुस्तकम् अस्ति, पुत्रः स्वीकरोति, पुत्र पुस्तकं स्वीकरोति। उत्तमं, सम्यक्। स्वीकरोति, स्थापयति, ददाति, सम्यक्। बालकः पुस्तकं स्वीकरोति, बालकः पुस्तकं स्थापयति, बालकः पुस्तकं ददाति, बालकः लेखनीं स्वीकरोति, बालकः लेखनीं स्थापयति, बालकः लेखनीं ददाति, सम्यक्। पश्यति, पश्यति, गच्छति, आगच्छति, वदति, पठति, लिखति,
वदति बालकः वेदं वदति, बालकः मन्त्रं वदति, बालकः मन्त्रं पठति, बालकः मन्त्रं लिखति, बालकः कथां वदति, बालकः कथां पठति, बालकः कथां लिखति। सम्यक्। बालकः विद्यालयं गच्छति, बालकः विद्यालयम् आगच्छति, बालकः कार्यालयं गच्छति, बालकः कार्यालयम् आगच्छति। अन्य कोऽपि वाक्यं वदति वा? सर्वं। बालकः बालकः, जनकः, पितामहः, जननी, बालिका, पुत्री सर्वम् उपयुज्यते। पुत्री श्लोकं वदति, पुत्री श्लोकं लिखति, पुत्री श्लोकं पठति, पुत्रीं श्लोकं वदति। सम्यक्। वदतु शर्मिला भगिनी। बालकः पुस्तकं ददाति, बालकः चित्रं पश्यति, सम्यक्। बालकः नदीं गच्छति, उत्तमम्। बालकः विद्यालयं आगच्छति, उत्तमम्। बालकः स्थालिकां स्थापयति, सम्यक्। बालकः चषकं ददाति, बालकः अंकनीं पश्यति। सम्यक्, उत्तमम्। सम्यक्, महान् सन्तोषः। क्षम्यतां, सारी मास्तु, क्षम्यतां वदतु। गायत्री भगिनी। क्षम्यतां, चिन्ता नास्ति। गायत्री भगिनी वदतु। जननी उपनेत्रं स्वीकरोति, जननी सङ्गणकं पश्यति, बालकः कार्यालयम् आगच्छति, नर्तकी कार्यालये आगच्छति, नर्तकी कार्यालये अस्ति, नर्तकी कार्यालयम् आगच्छति। भेदः अस्ति। जननी गृहे अस्ति, जननी गृहम् आगच्छति, जननी मन्दिरे अस्ति, जननी मन्दिरम् आगच्छति। बालकः मन्दिरं वदति, मन्दिरं वदति, पश्यति। मंदिरम देवालय। मंदिरम हमारी भाषा में इस्कॉन मंदिरम, कृष्ण मंदिरम। बालकः श्लोकं लिखति, कथा। जननी गृहं आगच्छति। सम्यक्, उत्तमम्। ददाति वदतु। पितामहः पुस्तकं ददाति। पितामहः किं ददाति वदतु। पितामहः पुस्तकं ददाति, पितामहः भगवद्गीतां ददाति। उत्तमम्। पितामहः उपनेत्रं ददाति, पितामहः चमसः ददाति। चमसः अस्ति, पितामहः ददाति। वाक्यं पितामहः चमसं ददाति। सम्यक्, उत्तमं। स्पष्टं भगिनि? स्पष्टम्। अन्य कोऽपि वदति वा? अस्तु, अहम् एकं कथां वदामि वा? आम् वदतु। आम्।
एकः काकः अस्ति। अस्तु, कथायाः नाम किम्? कथायाः नाम चतुरः काकः। अस्तु, एकः काकः अस्ति। काकस्य पिपासा अस्ति। काकः जलम् इच्छति। काकः अत्र पश्यति, जलं नास्ति। काकः तत्र पश्यति, जलं नास्ति। काकः वनं गच्छति। काकः वने एकः घटः अस्ति। काकः पश्यति, काकः एकं घटं पश्यति। घटे जलम् अस्ति, जलं स्वल्पम् अस्ति। काकः चिन्तयति, अहं जलं पिबामि, कथं पिबामि? काकः चिन्तयति। काकः एकम् उपायं करोति। काकः शिलाखण्डः अस्ति। काकः शिलाखण्डं स्वीकरोति, घटे स्थापयति। पुनः काकः शिलाखण्डं स्वीकरोति, घटे स्थापयति। जलम् उपरि उपरि आगच्छति। काकः जलं पिबति, आनन्देन गच्छति। काकः चतुरः किल? काकः चतुरः वा? आम्, काकः चतुरः। संस्कृतं सरलं किल? आनन्दम् सम्यक्। अस्तु, इदानीं कः वदति? कथां वदतु। चतुरः काकः वदति वा? सरलमस्ति किल? प्रयत्नं करोतु। करोमि। लघु लघु वाक्यं, सरलं वाक्यं। अहं प्रयत्नं करोमि। निश्चयेन शर्मिला भगिनी। काकं अस्ति। पुनः गायत्री भगिनी उच्चैः वदतु, चिन्ता नास्ति। काकं कः वदतु? तर्स्टि। जलम् इच्छति। जलम् इच्छति। काकं जलम् काकः जलम् इच्छति। काकः जलम् इच्छति। काकः तत्र पश्यति, यत्र पश्यति, जलं नास्ति। जलं नास्ति। काकः कृष्णं घटे पश्यति, घटं पश्यति। सम्यक्। काकः घटे पश्यति। जलं स्वल्पम् अस्ति। जलं स्वल्पं, घटे जलं स्वल्पम् अस्ति। काकः उपायं चिन्तयति। काकः उपायम् आगच्छति। सम्यक्। आगच्छति। काकः शिलाखण्डं ददति। स्वीकरोति, घटे स्थापयति। जलं उपरि उपरि आगच्छति। जलम् आगच्छति। उपरि उपरि आगच्छति। उपरि आगच्छति। काकं जलं पिबति। काकं जलं पिबति, आनन्देन गच्छति। आनन्देन गच्छति। उत्तमं, सम्यक्, उत्तमं भगिनि।
सम्यक्, महान् सन्तोषः। शर्मिला भगिनी वदतु। माताजि काकः कृष्णं चिन्तयति कृष्ण कृष्ण किं करणीयम् सम्यक्, कृष्ण किं करणीयम् सम्यक्, उत्तमम्। वदतु शर्मिला भगिनी। किं करणीयं मीन्स् किं करोमि, किं करोमि किं करोमि शर्मिला भगिनी वदतु। एकः काकः अस्ति। हम्म, अ, अ, काकः तृष्णा भवति। काकः पश्यति जलं नास्ति। अत्र पश्यति तत्र पश्यति सर्वत्र पश्यति, तथापि जलं न पश्यति। काकः चिन्तयति अहं किं करोमि। तथापि काकः वने गच्छति, वनं गच्छति, वनं गच्छति, वनं गच्छति। वने घटीं पश्यति। घटं पश्यति घटं पश्यति, घटी घटाः, घटं पश्यति, घटं पश्यति। घटे जलम् अस्ति। काकः काकः शिलाखण्डं पश्यति, शिलाखण्डं स्वीकरोति, घटे स्थापयति। अगेन पुनः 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 शिलाखण्डं स्वीकरोति, घटे स्थापयति। जलम् उपरि उपरि आगच्छति, जलं पीबति, गच्छति, आनन्देन गच्छति। सम्यक्, उत्तमम्। कृष्णा भगिनी अस्ति वा? वदति वा भगिनी? एकः काकः अस्ति। काकः तत्समये बहु उष्णताम् अस्ति। सरलं वदामः वा? इदानीं वयं बालकाः किल, सरलं वाक्यं वदामः। काकः जलम् इच्छति। काकः जलं शोधति, अत्र पश्यति तत्र पश्यति सर्वत्र पश्यति, जलं नास्ति। तदनन्तरं काकः वने गच्छति। वनं अद्य किं पठितवन्तः? वने गच्छति वा वनं गच्छति वा? वनं गच्छति। सम्यक्, काकः वनं गच्छति। एकः घटं पश्यति। घटं जलम् अस्ति, बहु अल्पजलम् अस्ति। काकः चिन्तनं करोति। काकः चिन्तनं करोति। काकः शिलाखण्डं पश्यति। शिलाखण्डं स्वीकरोति। तदनन्तरं शिलाखण्डं घटं स्थापयति। पुनः पुनः शिलाखण्डं घटं स्थापयति। जलं उपरि आगच्छति। काकः जलं पिबति। काकः आनन्देन गच्छति। सम्यक्, उत्तमं कृष्ण भगिनी, धन्यवादः। जनकराज प्रभुजी, पूर्णतारा भगिनी प्रयत्नं करोतु।
वदतु प्रभुजी। एकः काकः अस्ति। काकः कृते काकस्य कृते पिपासा भवति। अत्र काकस्य पश्यति पिपासा भवति। काकस्य पिपासा भवति। अत्र पश्यति जलं नास्ति, तत्र पश्यति जलं नास्ति, सर्वत्र पश्यति जलं नास्ति, कुत्रापि जलं नास्ति। भगिनी काकः अस्ति वा प्रभुजी? आम्। भगिनी भगिनी वदति वा? पुत्री माताजी, पुत्री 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 वदति वा? ओ, बहु सम्यक्। काकस्य वने गच्छति। पुनः वने चिन्तयतु। काकः काकः वने गच्छति, वनं गच्छति। आ। काकः वनं गच्छति। काकः घटं पश्यति। घटे जलं स्वल्पम् अस्ति। काकः चिन्तयति, कृष्णं चिन्तयति। कृष्णा कृष्णा किं करणीयं, कृष्णा कृष्णा किं करणीयं। काक एकः उपायं चिन्तयति। एकः उपायम् आगच्छति। काकः शिलाखण्डम् आनयति, घटे स्थापयति। पुनः पुनः शिलाखण्डम् आनयति, घटे स्थापयति। जलम् उपरि उपरि आगच्छति। काकः सन्तोषेण पिबति, जलं पिबति। काकः हरि हरि बोल इति गच्छति। सम्यक्, उत्तमम्। अस्तु, अन्येकं कार्यं कुर्मः वा? गणे ध्वनिमुद्रणम् ऑडियो फाइल्स् प्रेषयामः वा? चतुरः काकः। सम्यक्, उत्तमं। पूर्णधारा भगिनी प्रयत्नं करोति वा? एक काक अस्ति। काक पानी जलं जलं इच्छति। इच्छति। काक अत्र जलं पश्यति, तत्र जलं पश्यति, संयत्र जलं पश्यति, जलं नास्ति। काक वनं गच्छति, वनं एक घटम् अस्ति। घट पानी जलं अस्ति। काक शिलाखण्ड स्वीकरोति, जलं स्थापयति, जलम् ऊपर आगच्छति। काक जलं पिबति, काक आनन्देन गच्छति। उत्तमं, सम्यक्, उत्तमम्। अद्य ध्वनिमुद्रणं स्थापयतु, गणे स्थापयतु। सम्यक् सम्यक्, महान् सन्तोषः। सर्वे सम्यक् वदन्ति, उत्तमम्। अस्तु, शान्तिमन्त्रं वदामः, इदानीं समापयामः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः।
धन्यवाद भगिनी। धन्यवादः धन्यवाद माताजी धन्यवादः माताजि धन्यवादः माताजी हाँ, हरे कृष्ण।